मङ्गलाशासनम् श्रीमन्मङ्गलरूपाय श्रीविद्यानररूपिणे श्रीपादाय महेशाय दत्तात्रेयाय मङ्गलम् विष्णुरूपाय विज्ञाय ज्ञानरत्नप्रभाय च कलिकल्मषनाशाय दत्तात्रेयाय मङ्गलम् मूर्तित्रितयशीर्षाय भुक्तिमुक्तिप्रदाय च भक्तिमार्गप्रबोधाय दत्तात्रेयाय मङ्गलम् प्रपन्नपारिजाताय प्रसन्नात्मस्वरूपिणे योगविद्यास्वरूपाय दत्तात्रेयाय मङ्गलम् कर्माचरणदीक्षाय कल्याणगुणवार्धये धर्माय धर्मरक्षाय दत्तात्रेयाय मङ्गलम् गुरवे तत्त्वविद्यायै सद्योजाताय शर्मणे परमैश्वर्यपालाय दत्तात्रेयाय मङ्गलम् ध्येयाय ध्यानरूपाय मनुमार्गप्रवृत्तये मायामानुषवेषाय दत्तात्रेयाय मङ्गलम् धर्मसूत्राय वृत्तीनाम् योगिनाम् गुरवे तथा आदर्शमुनिमार्गाय दत्तात्रेयाय मङ्गलम् अविद्याभ्रान्तजन्तूनाम् तत्त्वमार्गोपदेशिने तापत्रयविदूराय दत्तात्रेयाय मङ्गलम् सहस्रारसुधापूरप्रकटीकृततेजसे ओजःपूर्णललाटाय दत्तात्रेयाय मङ्गलम् दशदिङ्मण्डलापूर्णप्रभुतागुणमूर्तये आर्तिनाशाय भक्तानाम् दत्तात्रेयाय मङ्गलम् वेदाय वेदवेद्याय वैद्याय भवरोगिणाम् योगिनाम् गुरवे नित्यम् दत्तात्रेयाय मङ्गलम् अनसूर्यापूर्वपुण्यफलरूपाय विष्णवे जिष्णवे खलभावानाम् दत्तात्रेयाय मङ्गलम् श्रीपद्मनाभकविना संस्तुताय शुभाप्तये आप्तरूपेण कृतये दत्तात्रेयाय मङ्गलम् दत्तात्रेयाय मङ्गलम् दत्तात्रेयाय मङ्गलम्।